आदित्यहृदयं स्तोत्रम् आगस्त्य ऋषिः। ॐ अस्य श्री आदित्यहृदयस्तोत्रमन्त्रस्य श्री आगस्त्य ऋषिः अनुष्टुपछन्दः। श्री आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। ॐ बीजं रश्मिमतेरीति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकं नीरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ ऋषादिन्यासः। ॐ अगस्त्यऋषये नमः। शिरसि अनुष्टुपछन्दसे नमः। मुखे आदित्यहृदयभूतब्रह्मदेवतायै नमः। हृदि ॐ बीजाय नमः। गुह्ये ॐ रश्मिमते शक्तये नमः। पादयोः ॐ तत्सवितुरित्यादि गायत्री कीलकाय नमः। नाभौ विनियोगाय नमः। सर्वाङ्गे इति ऋषादिन्यासः। अथ करन्यासः। ॐ रश्मिमते अङ्गुष्ठाभ्यां नमः। ॐ समुद्यते तर्जनीभ्यां नमः। ॐ देवासुरनमस्कृताय मध्यमाभ्यां नमः। ॐ विवस्वते अनामिकाभ्यां नमः। ॐ भास्कराय कनिष्ठिकाभ्यां नमः। ॐ भुवनेश्वराय करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिषडङ्गन्यासः। ॐ रश्मिमते हृदयाय नमः। ॐ समुद्यते शिरसे स्वाहा। ॐ देवासुरनमस्कृताय शिखायै वषट्। ॐ विवस्वते कवचाय हुं। ॐ भास्कराय नेत्रत्रयाय वौषट्। ॐ भुवनेश्वराय अस्त्राय फट् इति हृदयादिषडङ्गन्यासः। अथ आदित्यहृदयम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैच्छः समागम्य द्रष्टुमभ्यागतोरणम् उपाग्रम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गृह्यं सनातनं येन सर्वा नरीन्वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं क्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरग्नाम्लो कानपाती गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यापाम्पतिः पितरो वसवः साध्या यश्विनौ मारुतो मनुः वायुर्वहिन्ः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिद्वशः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः
व्योमनाथस्तमो भेदी ऋग्यजुषामपारगः घनवृष्टिरपां मित्रो विन्ध्यविधिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानश्च्युतेशाय सूर्यायादित्यवर्चसे भास्तवे सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षतेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठतः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव कृतनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः फलश्रुतिः एनमात्पसु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयनपुरुषः काश्चिन्नावसिदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगामच्च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षं वाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य रुष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रह्यष्यमाणः निशिचरपतिसंशयं विदित्वा सूरगणमध्यगतो वचस्त्वरेति इति यादित्यहृदयं मन्त्रम्।